ओ श्रीगुरुभ्यो नमः हरिः ॐ आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य मभ्यागतो रणम् उपगम्या प्रवेद्र ममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वानरेन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं नित्यमक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं। भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदःकालो यमः सोमो ह्यपां पतिः पितरोपसवः मरुतो मनुः वायुर्वह्निः प्रजाप्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागभस्तिमान् सुवर्णसदृशो भानुः दिवाकरः हरिदश्वःसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मधनः शम्भुस्त्वष्टामार्ताण्ड अंशुमान् हिरण्यगर्भःशिशिरस्तपनो भास्करो रविः अग्निगर्भोऽतेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋद्यदुःसामपारगः घनवृष्टिरपामित्रो विन्ध्यवीधी प्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नम नम पद्मबोधातांडा नमो नम ब्रह्मशानाच्युतेशा सूरिया वर्चे भास्वते सर्वक्षा रौद्रा वपुषे नम तमोघ्नाय हिमघ्नाय शुघ्नाया देवाय ज्योति शाम पतये नमः तप्त चामी कराभायvndहये विश्वकर्मणे नमस्तमोभि निग्नाया रुचये लोकसाक्षिणे नाशयत्येशै विभूतम तदेव सृजति प्रभुः पायत्येश तपत्येषा वर्षत्येश गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलम चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव कृतोनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन्पुरुषः कश्चिन्नावसीदतिराघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहू रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यम् प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा उत्थाय समुपागमतु सर्वयत्नेन महता वधे तस्य धृतो भवतु अथरविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचिरपतिसंक्षयम् विदित्वा सुरगणमध्यगतो वचस्वरेति ॐ शान्ति शान्ति शान्तिः